उतैनं गोपादृशन्नदृशन्नुदहान्यः उतैनं विश्वाभूताधिपदृष्टो मृगजातिनः नमो अस्तुनिभ्योतरं नमः प्रमुञ्चनं बृहस्पतियोरात्रिजोज्याम् याश्चते हस्त इषवः पदासा भगवो नमस्ते अस्माजुभायानागताय कृष्णवे उभाभ्यामुपते नमो बाहुभ्यां तव सन्मने परिते सन्मनो हेतिरस्मान्मृणक्तु विश्वतः अथो यदि गभिस्तवारे अस्मन् निजहितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाय विराजाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सत्पिञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रुषाय विद्याधिनेन्दानां पतये नमो नमो हरिकेशायोपवीतिने दुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्याय बलानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवत्कृतारूढवीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः चतुधाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिणिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते साधूनां पतये नमो नमो निचेरते परिचरायारण्यानां पतये विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः सुन्दरेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः पुराणेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषभ्योऽभ्यश्च वो नमो नमो मृगजभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने सभ्यस्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शितिभट्टाय च नमो मेरुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च द्वेप्याय च
चतुर्थाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च नमो वश्याय च नमो भेक्ष्याय च विद्युत्याय च नम ईश्रियाय च सत्याय च नमो वात्याय च रेष्मियाय च नमो वास्तव्याय च वास्तुपाय च शङ्गाय च पशुपतय च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो दूरे च हनीयते सत्याय च नमो लोक्याय च हत्याय च नम ऊर्ध्याय च सूर्ध्याय च नमः पर्याय च पर्णशक्याय च नमो पगुरमाणाय च भिक्षते च नम आख्यते च प्रक्षिदते च नमो वक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजिन्वत्केभ्यो नम आनिर्हरेभ्यो नम आमीवत्केभ्यः प्रलते अन्नसप्तते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां मामेर्मारोपो तेषां किञ्चनाममत् या ते रुद्रशिवा तनूः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजीतयानो गृणजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् विरातो रुद्रो ततो मयप्रतिक्षयद्वीराय नमसा विधेमते यच्छन्तयोस्त्रोह्यथा च नश्य सततयुवानं मृगमीशानो भगवः पराचीलामुखाकृधि सहस्राणि सहस्रशो ये रुद्रादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सत्पिण्डरामीलग्रीवाविलोहिताः ये भूतानामधिपतयो विशिखासक्तमर्दिनः ये अन्नेषु विविध्यन्ते पात्रेषु पिबतो जनाय ये पथां पथि रक्षय ऐलहृदाय व्युभः ये तीर्थानि प्रचलन्ति सृजावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वसङ्गादितन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिविजेषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्रातेर्दश दक्षिणा दश प्रतीचेर्दशो बीचेर्दश
शोद्वास्तेभ्यो नमस्ते नो मृषयं सुतेयं कृष्णायश्चोद्वे हितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्